Gurupyo Namaha. Welcome to your Divine Prayers channel. Learn chanting Sanskrit sloka with ease. The link for the previous parts is given in the description box. Today we will chant Gopala Vimshati. It is a 20-verse hymns by Swami Desikan, offers deep spiritual connection, fulfilling desires, granting wealth and providing liberation by focusing on Lord Krishna's charming childhood and divine acts, fostering love and experiencing his protective grace, leading to inner peace and divine blessings. Nikateshu Nishamayami Nityam Nigamantaira Dunapi Mrugya Manam Yamalajuna Dushta Balakelim Yamuna Sakshika Yauvanam Yuvanam Nikateshu Nishamayami Nityam Nigamantaira Dunapi Mrugya Manam Yamalajuna Dushta Balakelim Yamuna Sakshika Yauvanam Yuvanam निकटेषु निशामयामि नित्यं निगमान्तैरधुनापि मृग्यमानं यमलार्जुनदुष्टबालकेलिं यमुनासाक्षिकयौवनं युवानं पदवी मदवीयसीं विमुक्ते रटवीं सम्पदम्बु वाहयन्तीम् अरुणाधर साभिलाष वंसां करुणां कारण मानुषीं भजामि पदवी मदवीयसीं विमुक्ते रटवीं सम्पदम्बु वाहयन्तीम् अरुणाधर साभिलाष वंसां करुणां कारण मानुषीं भजामि पदवीमदवीयसीं विमुक्ते रटवीं सम्पदम्बुवाहयन्तीम् अरुणाधरसाभिलाषवंसां करुणां कारणमानुषीं भजामि अनिमेष निवेशनीय मक्ष्णो रजहद्यौवन माविरस्तु चित्ते कलहायित कुन्तलं कलापैः करुणोन्मादक विग्रहं महो मे अनिमेष निवेशनीय मक्ष्णो रजहद्यौवन माविरस्तु चित्ते कलहायित कुन्तलं कलापैः करुणोन्मादक विग्रहं महो मे अनिमेष निवेशनीयमक्ष्णो रजहद्यौवनमाविरस्तु चित्ते कलहायितकुन्तलं कलापैः करुणोन्मादकविग्रहं महो मे अनुयायी मनोज्ञ वंश नालैरवतु स्पर्शित वल्लवी विमोहैः अनग स्मित शीतलैरसौ माम् अनुकम्पा सरिदम्बुजैरपाङ्गैः अनुयायी मनोज्ञ वंश नालैरवतु स्पर्शित वल्लवी विमोहैः अनग स्मित शीतलैरसौ माम् अनुकम्पा सरिदम्बुजैरपाङ्गैः अनुयायी मनोज्ञवंशनालैरवतु स्पर्शितवल्लवी विमोहैः
अनगस्मितशीतलैरसौ माम् अनुकम्पासरिदम्बुजैरपाङ्गैः अधराहित चारु वंश नाला मकुटा लम्बी मयूर पिञ्छ मालाः हरिनील शिला विभङ्ग नीलाः प्रतिभाः सन्तु ममान्ति मप्रयाणे अधराहित चारु वंश नाला मकुटा लम्बी मयूर पिञ्छ मालाः हरिनील शिला विभङ्ग नीलाः प्रतिभाः सन्तु ममान्ति मप्रयाणे अधराहित चारु वंशनाला मकुटालम्बि मयूर पिञ्चमालाः हरिनीलशिला विभङ्गनीलाः प्रतिभाः सन्तु ममान्तिमप्रयाणे अखिला नवलोकयामि कालान् महिलादीन भुजान्तर स्न्यूनः अभिलाष पदं व्रजाङ्गनानाम् अभिलाक्रम दूरमाभिरूप्यम् अखिला नवलोकयामि कालान् महिलादीन भुजान्तर स्न्यूनः अभिलाष पदं व्रजाङ्गनानाम् अभिलाक्रम दूरमाभिरूप्यम् अखिला नवलोकयामि कालान् महिलादीनभुजान्तरस्न्यूनः अभिलाषपदं व्रजाङ्गनानाम् अभिलाक्रमदूरमाभिरूप्यम् हृदि मुग्धशिखण्डमण्डनो लिखितः केन ममैष शिल्पिना मदनातुरवल्लवाङ्गना वदनाम्बोज दिवाकरो युवा हृदि मुग्धशिखण्डमण्डनो लिखितः केन ममैष शिल्पिना मदनातुरवल्लवाङ्गना वदनाम्बोज दिवाकरो युवा हृदि मुग्धशिखण्डमण्डनो लिखितः केन ममैष शिल्पिना मदनातुरवल्लवाङ्गना वदनाम्बोज दिवाकरो युवा यदक्षर पदभ्रष्टं मात्राहीनं तु यत् भवेत् तत्सर्वं क्षम्यतां देव श्रीकृष्ण नमोऽस्तु ते विसर्गबिन्दु मात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व श्रीकृष्ण अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्य भावेन रक्ष रक्ष श्रीकृष्ण यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव श्रीकृष्ण नमोऽस्तु ते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि
भूतानि क्षमस्व श्रीकृष्ण अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष श्रीकृष्ण. Let's chant together Hare Krishna Mahamantra 3 times for the welfare of all living beings. Hare Krishna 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 Hare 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 Rama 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 Hare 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 Krishna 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 Hare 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 Rama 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 Hare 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 Krishna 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 Hare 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 Rama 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 Hare Hare. Hope you could follow along with me in chanting this sloka. More in queue. If you enjoyed this video, please like, share and click on the bell icon to subscribe and show your support.